ओम श्री सीतारामचंद्राभ्यां नमः। अथेकोनविंशः सर्गः। तस्मिन्नेव ततः काले राजपुत्री त्वनन्दिता रूपयौवन संपन्नं भूषणोत्तम भूषितं ततो दृष्ट्वैव वैदेही रावणं राक्षसाधिपं प्रावेपतवरारोहा प्रभाते कदली यथा उरुभ्यां मुदरं छाद्य बाहुभ्यां च पयोधरो उपविष्टा विशालाक्षी रुद्धिवरवर्णिनी दशग्रीवस्तु वैदेहीं रक्षितां राक्षसी गणे ददर्श दीनां दुःखार्तं नावं सन्नामिवार्णवे असंवृतायामाशीनां धरण्यां संसितव्रतां छिन्नां प्रपतितां भूमौ शाखामिव वनस्पते मलमण्डनदिग्धाङ्गीं मण्डनार्हा ममण्डनां मृणालीपङ्कदिग्धेव विभाति न विभाति च समीपं राजसिंहस्य रामस्य विदितात्मना संकल्पः संयुक्तैर्यान्तिमेव मनोरथे सुष्यन्तीं रुद्धिमेकां ध्यानशोकपरायणां दुःखस्यान्तमपश्यन्तीं रामं राममनुव्रतां चेष्टमानामथाविष्टां पन्नगेन्द्रवधूमिव धूप्यमानां ग्रहेणेव रोहिणीं धूमकेतुना वृत्तशीले कुले जातामाचारवती धार्मिके पुनः संस्कारमापन्नां जातामिव च दुष्कुले सन्नामिव महाकीर्तिं श्रद्धामिव विमानितां प्रज्ञामिव परीक्षीणामाशं प्रतिहतामिव आयतिमिव विध्वस्तामाज्ञं प्रतिहतामिव दीप्तामिव दिशं काले पूजामपहतामिव पौर्णमासीमिव निशां तमोग्रस्तेन्दुमण्डलां पद्मिनीव विध्वस्तां हत्सूरां चमूमिव प्रभामिव तमोध्वस्तामुपक्षीणामिवापगां वेदीमिव परामृष्टां शान्तामग्निशिखामिव उत्कृष्टपर्णकमलां वित्रासितविहङ्गमां हस्तिहस्तपरामृष्टामाकुलामिव पद्मिनीं प्रतिशोकातुरां शुष्कां नदीं विस्रावितामिव परयामृदयाहीनां कृष्णपक्षे निशामिव सुकुमारीं सुजाताङ्गीं रत्नगर्भगृहोचितां तप्यमानमिवोष्णेन मृणालीमचिरोद्धृतां गृहीतामालितां स्तम्भे यूथपेन विना कृतां निःश्वसन्तीं सुदुःखार्तं गजराजवधूमिव एकया दीर्घया वेण्या शोभमानामयत्नतः नीलया नीरदापाये वनराज्या महीमिव उपवासेन शोकेन ध्यानेन च भयेन च परीक्षीणां कृशां दीनाम् अल्पाहारां तपोधनाम् अयाचमानं दुःखार्तां प्राञ्जलिं देवतामिव भावेन रघुमुख्यस्य दशग्रीवपराभवं समीक्षमानां रुदतीमनिन्दितां सुपक्ष्मतां रायतशुक्ललोचनाम् अनुव्रतां राममतीव मैथिलीं प्रलोभयामास वधाय रावणः। इत्यार्थे श्रीमद् रामायणे वाल्मीकि आदि काव्ये सुंदरकांडे 19 सर्ग। ओम श्री सीतारामचंद्रार्पणमस्तु। अथ 20 सर्ग। स्वतां परिवृतां दीनां निरानन्दां तपस्विनीं साकारेण मधुरैर्वाक्यैर्न्यदर्शयत् रावणः मां दृष्ट्वा नागनासुरो गुहमानास्तनोदरम् अदर्शन् विवात्मानां भयान्नेतुं त्वमिच्छसि कामये त्वं विशालाक्षी बहुमन्यस्व मां प्रिये सर्वाङ्गगुणसम्पन्ने सर्वलोकमनोहरे नेह किञ्चिन् मनुष्या वा राक्षसा कामरूपिणः व्यप्सर्पतुते सीते भयं मत्तः समुत्थितं स्वधर्मो रक्षसां भीरु सर्वदैव न संशय गमनं वा परस्त्रीणां हरणं सम्प्रमथ्य वा एवं चैवमकामं त्वं न च स्पृक्ष्यामि मैथिली कामं कामः शरीरे मे यथा कामं प्रवर्ततां देविनेह भयं कार्यं मयि विश्वसीहि प्रिये प्रणयस्व च तत्त्वेन मयि बम्भूशोकलालसा एकवेणी अधः सज्जा ध्यानं मलिनमम्बरम् अस्थानेऽपि उपवासश्च नैतान्योपैकानि ते विचित्राणि च माल्यानि चन्दनान्यगुरूणि च विविधानि च वासांसि दिव्यान्याभरणानि च महार्हानि च पानानि शयनान्यासनानि च गीतं नृत्यं च वाद्यं च लभमां प्राप्य मैथिली स्त्रीरत्नमसिमैवं भूः कुरु गात्रेषु भूषणं मां प्राप्य हि कथं वा स्यास्त्वमनर्हासु विग्रहे इदं ते चारु सञ्जातं यौवनं ह्यति वर्तते यदतीतं पुनर्नैति स्रोतः स्रोतस्विनामिव त्वां कृत्वोपरतो मन्ये रूपकर्ता स विश्वकृत नहि रूपोपमा ह्यन्या तवास्ति शुभदर्शने त्वां समासाद्य वैदेही रूपयौवनशालिनीं कः पुनर्नातिवर्तेत साक्षादपि पितामह यद् पश्यामि ते गात्रं सितांशु सदृशानने तस्मिन् तस्मिन् पृथुश्रोणि चक्षुर्मम निबध्यते भव मैथिली भार्या मे मोहमेतं विसर्जय बहुवीनामुत्तमस्त्रीणां ममाग्रमहिषी भव लोकेभ्यो यानि रत्नानि सम्प्रमथ्याहृतानि मे तानि ते भीरु सर्वाणि राज्यं चैव ददामि ते विजित्य पृथिवीं सर्वां नानानगरमालिनीं जनकाय प्रदास्यामि तव हेतोर्विलासिनी नेह पश्यामि लोकेऽन्यं जो मे प्रतिबलो भवेत् पश्य मे सुमहद्बीर्जमप्रतिद्वन्द्वमाहवे असकृत्संयुगे भग्ना मया विमृतध्वजाः असक्ताः प्रत्यनीकेषु स्थातुं मम सुरासुरा इच्छमां क्रेतामद्य प्रतिकर्म तवोत्तमं
सुप्रभान्यवसज्जन्तां तवांगे भूषणानि हि साधु पश्यामि ते रूपं सुयुक्तं प्रतिकर्माभिसंयुक्तां दाक्षिण्येन वरानने भुङ्क्ष भोगान् यथा कामां पिबभीरुरमस्व च यथेष्टं च प्रयच्छत्वं पृथिवीं वा धनानि च ललस्व मयि विस्रब्धा धृष्टमाज्ञापयस्व च मत्प्रसादा ललन्त्याश्च ललतां बान्धवस्तव रिद्धिं ममानुपश्यत्वं श्रियं भद्रे यशस्विनी किं करिष्यसि रामेण सुभगे चीरवासिना निक्षिप्त विजयो रामो गतश्रीर्वनुगोचरः व्रतिस्थण्डिल सायी च संके जीवति वानवा नहि वैदेहि रामस्त्वां द्रष्टुं वाप्युपलभ्यते पुरा बलाकैरसितैर्मेघैर्ज्योत्स्नामिवावृतां न चापि मम हस्तात् त्वां प्राप्तुमर्हति राघव हिरण्यकशिपुः कीर्तिर्मिन्द्रहस्तगतामिव चारुस्मिते चारुदती चारुनेत्रे विलासिनी मनोहरसि मे भीरु सुपर्णः पन्नगं यथा कृष्टकौशेयवसनां तन्वीमप्यनलङ्कृतां त्वां दृष्ट्वा स्वेषु दारेषु रतिं नोपलभाम्यहम् अन्तःपुरनिवासिन्यः स्त्रियः सर्वगुणान्विताः यावत्यो मम सर्वासाम् ऐश्वर्यं कुरु जानकी मम ह्यसित केशान्ते त्रैलोक्यप्रवरस्त्रियः तास्त्वां परिचरिष्यन्ते श्रियमप्सरसो यथा यानि वै श्रवणे शुभ्रूरत्नानि च धनानि च तानि लोकांश शुश्रोणि मया भुङ्क्षु यथा सुखम् न रामस्तप्सा देवी न बलेन च विक्रमै न धनेन मया तुल्यस्तेजसा यशसा पिब विहर रमस्व भुङ्क्ष भोगान् धननिचयं प्रदिशामि मेदिनीं च मयि लललने यथा सुखं त्वं त्वयि च समेत्य ललन्तु बान्धवास्ते कुसुमिततरुजालसन्ततानि भ्रमरयुतानि समुद्रतीरजानि कनकविमलहारभूषिताङ्गी विहर मया सह भीरुकाननानि। जय जय। इतिहास श्रीमद् रामायणे वाल्मीकि आदि काव्ये सुंदरकांडे विंशः। ओम श्री सीतारामचंद्रार्पणमस्तु। एकविंशः सर्गः। तस्य तद्वचनं श्रुत्वा सीता रौद्रस्य रक्षसः आर्तादीनस्वरादीनं प्रत्युवाच ततः शनैः दुःखार्ता रुदति सीता वेपमाना तपस्विनी चिन्तयन्ती वरारोहा पतिमेव पतिव्रता तृणमन्तरतः कृत्वा प्रत्युवाच शुचिस्मिता निवर्तय मनोमत्तः स्वजने प्रियतां मनः न मां प्रार्थितुं युक्तस्त्वं सिद्धिमेव पापकृत् अकार्यं न मया कार्यमेकपत्न्या विगर्हितं कुलं सम्प्राप्तया पुण्यं कुले महति जातया एवमुक्त्वा तु वैदेही रावणं तं यशस्विनी रावणं पृष्ठतः कृत्वा भूयो वचनमब्रवीत् नाहमौपैकी भार्या परभार्या सती तव साधु धर्ममवेक्षस्व साधु साधु व्रतं चर यथा तव तथान्येषां रक्षादारा निशाचर आत्मानमुपमां कृत्वा स्वेषु दारेषु रम्यताम् अतुष्टं स्वेषु दारेषु चपलं चपलेन्द्रियं नयन्ति निकृतप्रज्ञं परदाराः पराभवम् इह संतो न वासन्ति सतो वा नानुवर्तसे यथा हि विपरीता ते बुद्धिराचारवर्जिता बचो मिथ्या प्रणीतात्मा पथ्यमुक्तं विचक्षणे राक्षसानामभावाय त्वां वा न प्रतिपद्यसे अकृतात्मानमासाद्य राजानमनये रतं समृद्धानि विनश्यन्ति राष्ट्राणि नगराणि च तथैव त्वां समासाद्य लङ्कारत्नौघसङ्कुलापराधात्तवैकस्य न चिरात् विनशिष्यति स्वकृतेर्हन्यमानस्य रावणादीर्घदर्शिना अभिनन्दन्ति भूतानि विनाशे पापकर्मणा एवं त्वां पापकर्माणं वक्षन्ति निकृता जना दिष्ट्यैतद्व्यसनं प्राप्तो रौद्र इत्येव हर्षिता शक्या लोभयितुं नाहम् ऐश्वर्येण धनेन वा अनन्या राघवेणाहं भास्करेण यथा प्रभा उपधाय भुजं तस्य लोकनाथस्य सत्कृतं कथं नामोपधास्यामि भुजमन्यस्य कस्यचित् अहमौपैकी भार्या तस्यैव च धरापते व्रतस्नातस्य विद्येव विप्रस्य विदितात्मनः साधु रावण रामेण मां समानाय दुःखितां वने वासितया सार्धं करण्येव गजाधिपं मित्रमौपैकं कर्तुं रामः स्थानं परिप्सता बंधम चानिच्छता घोरं त्वया सो पुरुषर्षभ विदिता सर्वधर्मज्ञः शरणागतवत्सलः तेन मैत्री भवतु ते यदि जीवितुमिच्छसि प्रसादयस्वत्वं चैनं शरणागतवत्सलं मां चास्मै प्रेतो भूत्वा निर्यातयितुमर्हसि एवं हि ते भवेत् स्वस्ति सम्प्रदाय रघुत्तमे अन्यथा त्वं हि कुर्वाणः परां प्राप्स्यसि चापदं वर्जयेत् भद्रमुत्सृष्टं वर्जयेदन्तकस्थिरं त्वद्विधं न तु संक्रुद्धो लोकनाथः स राघवः रामस्य धनुषः शब्दं श्रोष्यसि त्वं महास्वनं शतक्रतु विशिष्टस्य निर्घोषमसनेरिव इह शीघ्रं सुपर्वाणो ज्वलितास्त्यायुवोरगाः इसवो निपतिष्यन्ति रामलक्ष्मणलक्षिताः रक्षांसि निहनिष्यन्तः पूर्जामस्यां न संशयः असम्पातं करिष्यन्ति पतन्तः कङ्कवाससः राक्षसेन्द्रमहासर्पान् स रामगरुडो महान्
उद्धरिष्यति वेगेन वैनतेयैवोरगान् अपनेष्यति मां भर्ता त्वत्तः शीघ्रमरिन्दमः असुरेभ्यः श्रियं दीप्तां विष्णुस्त्रिभिरिव क्रमे जनस्थाने हतस्थाने निहते रक्षसां बले असक्तेन त्वया रक्षा कृतमेतदसाधु वै आश्रमं तत्तयोः शून्यं प्रविश्य नरसिंहयोः गोचरं गतियोर्भ्रात्रोरपनीता त्वया धम नहि गन्धमुपाघ्राय रामलक्ष्मणयोस्त्वया शक्यं सन्दर्शने स्थातुं सुनाशार्दूलयोरिव तस्य ते विग्रहे ताभ्यां युगग्रहणमस्थिरं वृत्रस्थेवेन्द्रबाहुभ्यां बाहोरेकस्य विग्रहे क्षिप्रं तव स नाथो मे रामः सौमित्रिणा सह तोयमल्पमिवादित्य प्राणानादास्यते सरेः प्राणानादास्यते सरे गिरिं कुबेरस्य गतोत्थवालयं सभां गतो वा वरुणस्य राज्ञः असंशयं दासरथिर्विमोक्षसे महाद्रुमः कालः तोषणेरिव। इत्यार्थे श्रीमद् रामायणे वाल्मीकि आदि काव्ये सुंदरकांडे एकविंशः श्री सीतारामचंद्रार्पणम् अस्तु। अथ द्वाविंशः सर्गः। सीताया वचनं श्रुत्वा परुषं राक्षसेश्वरा प्रत्युवाच ततः सीतां विप्रियं प्रियदर्शनां यथा यथा शान्तयित्वा यथा यथा शान्तयिता वश्यः स्त्रीणां तथा तथा यथा यथा प्रियं वक्ता परिभूतस्तथा तथा सन्यच्छति मे क्रोधं त्वयि कामः समुत्थितः द्रवतो मार्गमासाद्य हयानि विसुधारते मामः कामो मनुष्याणां यस्मिन् किल निबध्यते जने तस्मिन् तनुक्रोशः स्नेहस्य किल जायते तस्मात् कारणान् न त्वां घातयामि वरानने वधार्हमानार्हं मिथ्या प्रव्रजने रतां परुषाणि हि वाक्यानि यानि यानि ब्रवीषि मां तेषु तेषु बधो युक्तस्तव मैथिली दारुणः एवमुक्त्वा तु वैदेहीं रावणो राक्षसाधिपः क्रोधसंरम्भ संयुक्तः सीतामुत्तरमब्रवीत् द्वौ मासो रक्षितव्यो मे जो वधिस्ते मया कृतः ततः शयनमारोह मम त्वं वरवर्णिनि द्वाभ्याम् ऊर्ध्वं तु मासाभ्यां भर्तारं मामनिच्छतिं मम त्वां प्रातरासार्थे सूदाश्यन्ति खण्डशः तां भर्त्स्यमानां सम्प्रेक्ष्य राक्षसेन्द्रेण जानकीं देवगन्धर्वकन्यास्ता विषेदुर्विकृते क्षणा ओष्ठप्रकारैरपरा नेत्रैर्वक्त्रैस्तथा परा सीता माश्वासयामासुस्तर्जितां तेन रक्षसा ताभिराश्वासिता सीता रावणं राक्षसाधिपम् उवाचात्महितं वाक्यं वृत्तशौटिर्जगर्वितं नूनं न ते जनः कश्चिदस्मिन् निःश्रेयसे स्थितः निवारयति जो न त्वं कर्मणोऽस्माद् विगर्हितात् मां हि धर्मात्मनः पत्नीं सचीं सचीपते त्वदन्यस्त्रिषु लोकेषु प्रार्थयेन मनसापि कः राक्षसाधं रामस्य भार्याममित तेजसा उक्तवानसि यत् पापं क्व गतस्तस्य मोक्षसे यथा दृप्तश्च मातङ्गः सशश्च सहितो वने तथा द्विरद्वदरामस्त्वं नीचसवत् स्मृता स्वत्वमिक्ष्वाकुनाथं वै क्षिपन्निह न लज्जसे चक्षुषो विषये तस्य न यावदुपगच्छसि इमे ते नयने क्रूडे विकृते कृष्णपिङ्गले क्षितौ न पतिते कस्मान् मामनार्य निरीक्षतः तस्य धर्मात्मनः पत्नीष्णुखा दशरथस्य च कथं व्याहर्तो मां ते न जिह्वा पापशीर्जति असन्देशात् पुरामस्य तपसश्चानुपालनात् न त्वं कुर्मि दशग्रीवा भस्मारः तेजसा नापहर्तुं हम शक्या तस्य रामस्य धीमता विधिस्तवधार्थाय विहितो नात्र संशय सूरेण धनदभ्रात्रा बलिः समुदितेन च अपोह्य रामं कस्माच्चिद्दारचौर्यं त्वया कृतं सीताया वचनं श्रुत्वा रावणो राक्षसाधिपः विवृत्य नयने क्रूडे जानकीमन्ववैक्षत नीलजीमुत्सङ्कासो महाभुज शिरोधरा सिंह सत्वगति श्रीमान दीप्तजिह्वोग्रलोचनः चलाग्रमुकुटप्रांशुश्चित्रमाल्यानुलेपनः रक्तमाल्याम्बरधरस्तप्ताङ्गदविभूषणः श्रोणीसूत्रेण महता मेचकेन सुसंवृता अमृतोत्पादनेन द्वौ भुजङ्गेनैव मन्दरः ताभ्यां सपरिपूर्णाभ्यां भुजाभ्यां राक्षसेश्वरः शुशुभे चलसङ्कासः शृङ्गाभ्यामिव मन्दरः तरुणादित्यवर्णाभ्यां कुण्डलाभ्यां विभूषितः रक्तपल्लवपुष्पाभ्याम् अशोकाभ्यामिवाचलः सकल्पवृक्षप्रतिमो वसन्त इव मूर्तिमान् श्मशानचैत्यप्रतिमो भूषितोऽपि भयङ्करः अव्यक्षमाणो वैदेहीं कोपसंरक्तलोचनः उवाच रावणः सीतां भुजङ्ग इव निःश्वसन् अनयेनाभिसम्पन्नमर्थहीनमनुव्रते नास्याम्यह मध्यत्वां सूर्यः सन्ध्यामिवोजसा इत्युक्त्वा मैथिलीं राजा रावणः शत्रुरावणः सन्ददर्श ततः सर्वा राक्षसीर्घोरदर्शना एकाक्षीमेककर्णां च कर्णप्रावरणां तथा गोकर्णी हस्तिकर्णी च लम्बकर्णीमकर्णिकाम् गोकर्णीं हस्तिकर्णीं च लम्बकर्णीमकर्णिकां हस्तिपद्य स्वपद्यौ च गोपदीं पादचूलिकां
एकाक्षीमेकपादीं च पृथुपादीमपादिकाम् अतिमात्रशिरोग्रीवाम् अतिमात्रकुचोदरीम् अतिमात्रास्य नेत्रां च दीर्घजिह्वानखामपि अनासिकां सिंहमुखीं गोमुखीं सुकरीमुखीं यथा मदवस्गा सीता क्षिप्रं भवति जानकी तथा कुरुत राक्षस्य सर्वः क्षिप्रं समेत्य वा प्रतिलोमानुलोमैश्च सामदानादिभेदने आवर्जयत् वैदेहीं दण्डस्योद्यमनेन च इति प्रतिशमादिश्य राक्षसेन्द्रः पुनः पुनः काममन्युपरीतात्मा जानकीं प्रतिगर्जत उपगम्य ततः क्षिप्रं राक्षसी धान्यमालिनी परिस्वज्य दशग्रीवमिदं वचनमब्रवीत् मया क्रीड महाराज सीतया किं तवानया विवर्णया कृपणया मानुष्या राक्षसेश्वर नूनमस्यां महाराज न देवा भूभषत्तमान् विधत्यमरश्रेष्ठास्तव बाहुबलार्जितान् अकामां कामयानस्य शरीरमुपतप्यते इच्छतिं कामयानस्य प्रीतिर्भवति शोभना एवमुक्तस्तु राक्षस्या समुत्क्षिप्तस्ततो बलि प्रहसन्मेघशङ्कासो राक्षसः स न्यवर्तत प्रस्थितः स दशग्रीवः कम्पयन्निव मेदिनीं ज्वलद्भास्करशङ्कासं प्रविवेश निवेशनं देवगन्धर्वकन्याश्च नागकन्याश्च शास्ततः परिवार्य दशग्रीवं प्रविशुस्ता गृहोत्तमं स मैथिलीं धर्मपरामवस्थितां प्रवेपमानं परिभर्त्य रावण विहाय सीतां मदनेन मोहितः स्वमेव भीष्म प्रविवेश रावणः। इत्यार्थे श्रीमद् रामायणे वाल्मीकि आदि काव्ये सुंदरकांडे 22 सर्गः। ओं श्री सीतारामचंद्रार्पणमस्तु। ओं यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद पुरुषोत्तमा। ओं श्री सीतारामार्पणम्।